त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाकैर्बिल्वपत्रैश्च अस्चिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पितम् सालग्रामेषु विप्रेषु तटाके वनकूपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम् एकं च बिल्वपत्रैश्च कोटियज्ञफलं लभेत् महादेवैश्च पूजार्थम् एकबिल्वं शिवार्पितम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्या एकबिल्वं शिवार्पितम् उमया सह देवेशं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम्।